ज्वलन्ति तेजसा यस्य तं ज्वलन्तं नमाम्यहम्। सर्वं त्र्यैरपि विना सर्वं सर्वत्र सर्वदा यो जानाति नमाम्याद्यं तमहं सर्वतोमुखम्। नरवत्सिंहवश्चैव यस्य रूपं महात्मनः महासटं महादंष्ट्रं तं नृसिंहं नमाम्यहम्। यन्नामस्मरणात् भीताः भूतवेदाळराक्षसाः रोगाद्याश्च प्रणश्यन्ति भीषणं तं नमाम्यहम्। सर्वोऽपि यं समाश्रित्य सकलं भद्रमश्नुते श्रिया च भद्रया जुष्टः यस्तं भद्रं नमाम्यहम्।